सर्वभूतैकप्रदां श्रद्धामि मूर्तिं सुरभिं नमामि परमात्मिकां वाचां पद्मालयां पद्मासुते स्वाहा स्वरां सुनासिनीं नमामि धर्मनिलयां करुणां लोकमातरं पद्मप्रियां पद्महस्तां पद्माक्षीं पद्मसुन्दरीं पद्मोद्भवां नमामि चन्द्रवदनां चन्द्रां चन्द्रसहोदरीं चतुर्भुजां चन्द्ररूपां इन्दिरां नववेस्मदकानन्दां वरलक्ष्मीं वसुप्रदां सुमामिरण्यप्रापन्नां नमामि भुवनेश्वरीं लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गरामेश्वरीं दासीभूतसमस्तदेववनितां लोकैर्गर्भगौरी लक्ष्मीं प्रसीद सततं प्रमतां शरण्योति कोटिजन्मदरिद्रतः भृगवारे समाप्तिमान् पठेत् वत्सरमात्रकम् अष्टैश्वर्ये नित्यं सर्वदुःखोपशान्तये पठन्तु चिन्तये देवीं सर्वाभयोनिनेता साक्षी मुकुन्दो वितविक्रमः अम्बो निधननन्दात्मा महोदधिसयोत्तकः आयो महावराहो गोविन्दाशुषेणाहनकाङ्गली पूज्यो भूषणो भूति विशोकाशोकनाशनः आच्यस्मानस्य कुम्भो विशुद्धात्मा विशोचारुवासं चतुर्भुजं वैकुण्ठचूडाङ्गं कृष्णं वन्दे जगद्गुरुं उत्पल्लवद्भद्राकृष्णं वन्दे जगद्गुरुं मन्दारसंयुक्तं चारुवासं चतुर्भुजं वैकुण्ठचूडाङ्गं कृष्णं वन्दे जगद्गुरुं उत्पल्लवद्भद्राक्षं नीलजीमोदसन्निभं यादवानां शिरोरत्नं कृष्णं वन्दे जगद्गुरुं रुक्मिणीकेलि संयुक्तं पीताम्बरशोभितम् अवाप्तदलसीकरणं